नमस्कार मित्राणि, शुभ संध्या। संस्कृत भाषा यदि साम्प्रतिक काले समग्र भारतवर्षेण इतोपि विश्वे यदि परिव्याप्ता अस्ति तस्य मुख्य कारणं भवति तस्य साहित्यमेव। संस्कृत साहित्य कारणात् एव संस्कृतं समग्र विश्वे एव स्वस्य आदृतमेव वर्धयति। केवलं संस्कृतमिति न, अन्यभाषा अपि सन्ति यस्याः भाषायाः साहित्यं यावत् समृद्धा भवति सा भाषा तावती एव समृद्धा भवति एव। अद्य वयं चर्चां कुर्मः संस्कृत साहित्य सम्पर्कीय केचन परीक्षोपयोगी महत्वपूर्ण प्रश्नानां विषये। ये प्रश्नाः खलु शिक्षाशास्त्री प्रवेशपरीक्षार्थम् ये केऽपि सिद्धतां कुर्वन्ति तेषां कृते केवलम् उपाधेयः इति न, इतोपि ये खलु अन्य परीक्षार्थं यथा सिद्धतां कुर्वन्ति तेषां सर्वेषां कृते अपि महत्वपूर्णं भवति एव। अद्य चर्चां कुर्मः संस्कृत साहित्य सम्बन्धीय प्रश्नोत्तराणां विषये एव। इदानीं पर्यन्तं वयं वेदानां विषये चर्चां कृतवन्तः, दर्शनानां सम्पर्के अपि चर्चितवन्तः। यदि एतत् सर्वं भवन्तः न दृष्टवन्तः साहित्यसम्बन्धीय वीडियो, अत्र उपरि ऐ बटन् मध्ये तेषां लिङ्क् उपलभ्यते, गत्वा द्रष्टुम् अर्हन्ति एव। सम्प्रति पश्यामः एव प्रथमः प्रश्नः किम् अस्ति। प्रारम्भिकसमये प्रश्नः भवति एव यजुर्वेदसम्पर्कात्, वेदविभागात् प्रश्नः अस्ति। वेदविषये तु जानीमः एव। प्रथमः प्रश्नः भवति यजुर्वेदः कतिधा विभज्यते। प्रारंभिक समय प्रथम प्रश्न अस्ति यजुर्वेदः कतिधा विभज्यते। चत्वारि विकल्पाः सन्ति। एकमस्ति द्विधा, त्रिधा, पञ्चधा, सप्तधा। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। यजुर्वेद कतिधा विभज्यते इति वेद सम्पर्कीय अस्ति। एकवारं किञ्चित् स्पष्टतां करोमि वेदानां विषये। वयं जानीमः एव चत्वारः वेदाः सन्ति। ये वर्तन्ते खलु ऋग्वेद, पुनश्च अनन्तरम् अस्ति यजुर्वेद, पुनश्च सामवेद, अनन्तरम् अस्ति अथर्ववेद। एवं प्रकारेण वेदाः चतुर्षु भागेषु विभक्ताः सन्ति एव। ऋग्वेद यद्भवति तद् किं भवति, पद्यात्मकं भवति, पुनश्च मन्त्रयुक्तं भवति। यजुर्वेद गद्यात्मकं भवति। अतः यजुर्वेद किं भवति, भागद्वयं भवति। एकं भवति शुक्लयजुर्वेद, अन्यम् एकम् अस्ति कृष्णयजुर्वेद। एवं प्रकारेण यजुर्वेदस्य भागद्वयं भवति। अनन्तरम् अस्ति सामवेद, सामवेद गानात्मकं भवति। अनन्तरम् अस्ति अथर्ववेदः। एवं प्रकारेण वेदाः चतुर्षु भागेषु विभक्ताः सन्ति एव। अत्र प्रश्नः किम् आसीत्, यजुर्वेदः कतिधा, तत्र भवन्तः लेखितुं पारयन्ति यजुर्वेदः द्विधा। नाम कौतौ इत्युक्ते एकं भवति कृष्णयजुर्वेदः, अपरम् एकम् अस्ति शुक्लयजुर्वेदः। एवं प्रकारेण यजुर्वेदः द्विधा भवति एव। पुनश्च किञ्चित् वेदानां विषये वदामि। चत्वारः वेदाः सन्ति। सर्वप्राचीनवेदं किमस्ति चेत् भवन्तः तत्र लेखितुं पारयन्ति ऋग्वेदः इति। स्मरणे स्थापयन्तु। सर्वप्राचीनवेदः कः अस्ति इत्युक्ते सर्वप्राचीनवेदः ऋग्वेदः एव भवति, सर्वप्राचीनवेदः एव। अतः एतत् विषये अपि किञ्चित् ज्ञानं दातव्यमेव। सामान्यविषये तु ज्ञातव्यमेव। यथा चत्वारः वेदाः सन्ति ते च वर्तन्ते ऋक्, यजुर्, साम, अथर्व। ऋग्वेद यद् अस्ति सर्वप्राचीनं भवति। यजुर्वेद गद्यात्मकः अस्ति। पुनश्च यजुर्वेदस्य अपि भागद्वयं भवति। एकमस्ति शुक्लयजुर्वेद, अन्यमेकं कृष्णयजुर्वेद। अनन्तरं सामवेद, अथर्ववेद। एवं प्रकारेण चत्वारः वेदाः सन्ति एव। अस्तु, अग्रे पश्यामः। द्वितीयं प्रश्नं पश्यन्तु। वेदाङ्गानि कति। प्रश्नः भवति वेद अङ्गानि कति इति प्रश्नं भवति एव। वेदाङ्गानि अथवा वेदपुरुषस्य अङ्गानि कति। एवं प्रकारेण वेदाङ्गानि इति कुत्रचित् आगच्छति। अन्य केषुचित् स्थानेषु किं भवति, वेदपुरुषस्य कति अङ्गाः भवन्ति एवमपि प्रश्नः भवति एव। अतः एतत् किञ्चित् सामान्यरूपेण ज्ञातव्यमेव। वेदाङ्गानि कति। चत्वारः विकल्पाः सन्ति। चत्वारः, पञ्चः, षट्, द्वय। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। कति वेदाङ्गानि सन्ति। चत्वारः, पञ्च, षट्, द्वौ। पश्यामः चेत् अत्र समीचीनम् उत्तरं किं भवति, षड् वेदाङ्गानि सन्ति। अत्र समीचीनम् उत्तरं भवति तृतीयविकल्पः षड् वेदाङ्गानि सन्ति। एकवारं पश्यन्तु। एतद् भवति वेदपुरुषः। वेदपुरुषस्य किं किम् अस्ति। प्रारम्भिकसमये पश्यन्तु नेत्रं। वेदपुरुषस्य नेत्रं भवति ज्योतिषं। ज्योतिषं किं भवति, वेदपुरुषस्य नेत्रं भवति। नेत्रात् परं कस्य स्थानम् आगच्छति, कर्णं। कर्णं भवति वेदपुरुषस्य निरुक्तः। निरुक्तः किं भवति, वेदपुरुषस्य कर्णौ। तदनु अस्ति नासिका। शिक्षा भवति नासिका। शिक्षा किम् अस्ति, वेदपुरुषस्य नासिका भवति। अनन्तरम् अस्ति मुखं। मुखं भवति व्याकरणं। मुखं व्याकरणं स्मृतम् इति वाक्यमपि प्रसिद्धम् अस्ति एव। अतः किञ्चित् पुनश्च वदामि। ज्योतिषं भवति चक्षु, निरुक्तः भवति कर्णः, शिक्षा भवति नासिका, मुखं भवति व्याकरणम्। अनन्तरम् अस्ति कः, हस्तौ। हस्तौ भवति कल्प। कल्प भवति हस्तौ। अनन्तरं पादौ भवति छन्द। पादौ किं भवति, छन्दः भवति एव।
अतः एतद् ज्ञातव्यमेव। पुनश्च एकवारं स्पष्टतां करोमि वेदाङ्गपुरुषविषये। षड् वेदाङ्गानि सन्ति। ते च वर्तन्ते ज्योतिषं नेत्रमुच्यते, कर्णः निरुक्तः उच्यते, शिक्षा नासिका उच्यते, मुखं व्याकरणम् उच्यते, कल्पः हस्तौ उच्यते, पुनश्च छन्दः भवति पादौ भवति एव। अतः एतत् प्रकारेण किं भवति, वेदाङ्गपुरुषस्य षड् अङ्गानि भवति। अतः अत्र समीचीनम् उत्तरं किम् अस्ति, तृतीयविकल्पः षडङ्गानि एव वेदाङ्गपुरुषस्य भवति एव। परवर्ति प्रश्नं प्रति गच्छन्तु। परवर्ति प्रश्नः अस्ति, एतेषु कः निरुक्तकारः इति। एतेषु ये खलु चत्वारः विकल्पाः सन्ति, तेषु निरुक्तकारः कः भवति। चत्वारः विकल्पाः सन्ति, यास्कः, शायणः, भरतमुनिः, गौतमः। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। एतेषु कः निरुक्तकारः भवति, निरुक्तकारः कः अस्ति। निरुक्त इति तु ज्ञातवन्तः एव। निरुक्तः किं भवति, वेदाङ्गपुरुषे एव निरुक्तः अस्ति। कुत्र आगच्छति वेदाङ्गपुरुषे, कर्णः भवति निरुक्तः। कः एतेषु निरुक्तकारः अस्ति। अत्र पश्यामः चेत् समीचीनम् उत्तरं भवति, निरुक्तकारः भवति यास्कः। समीचीनं विकल्पः अत्र किम् अस्ति, निरुक्तकारः भवति यास्कः एव निरुक्तकारः भवति। अन्येषां विकल्पानां विषये अपि ज्ञातव्यं। भिन्नभिन्नरूपेण प्रश्नः भवितुम् अर्हन्ति। एतेषु सायणपुरुषः कः अस्ति अथवा सायणकारः कः अस्ति, अथवा भरतमुनिः कः अस्ति, एवमपि प्रश्नः भवितुम् अर्हति। गौतमः कः अस्ति, एतादृशः अपि प्रश्नः भवितुम् अर्हति। अतः एतेषां विकल्पानां विषये अपि ज्ञातव्यमेव। सायणः कः भवति, वेदभाष्यकारः अस्ति एव। वेदभाष्यकारः भवति सायणाचार्यः। अतः सायणाचार्यः प्रश्नः भवितुम् अर्हति। सायणाचार्यः कः, वेदभाष्यकारः भवति सायणाचार्यः। अनन्तरम् अस्ति, पश्यन्तु, भरतमुनेः संस्कृतक्षेत्रे योगदानं महत्त्वपूर्णं भवति। यद् नाट्यशास्त्रम् अस्ति, नाट्यशास्त्रस्य रचनाकारः भवति भरतमुनिः। अत्यन्तं महत्त्वपूर्णं प्रश्नं भवति। हिंदी साहित्य जगते अपि भरतमुनिम् एव भारतस्य नाट्यशास्त्रमेव किं चिन्तयन्ति, पञ्चमवेदम् इति चिन्तयन्ति। संस्कृतसाहित्य इतिहासे वयं महाभारतं पञ्चमवेद इति वदामः, किन्तु भरतमुनिः किं करोति, भरतमुनेः एव नाट्यशास्त्रमेव ते हिंदी साहित्यक्षेत्रे पञ्चमवेदम् इति चिन्तयन्ति। भरतमुनेः रचना किम् अस्ति, नाट्यशास्त्रम्। एतद् किञ्चित् स्मरणे स्थापयन्तु। सायणमहोदयः वेदभाष्यकारः, शायणः वेदभाष्यकारः भवति, भरतमुनिः भवति नाट्यकारः, नाट्यशास्त्रस्य रचयिता। अनन्तरम् अस्ति गौतमः। गौतमस्य विषये अपि किञ्चित् ज्ञातव्यं। महर्षि गौतमः भवति अथवा गौतममुनिः भवति न्यायदर्शनस्य प्रवक्ता एव। प्रवक्ता आचार्यः भवति न्यायदर्शनस्य। तस्य अन्य एकः अपि नाम अस्ति, यद् भवति अक्षपादगौतमः इति। स शिष्यः आसीत् वेदव्यासस्य। वेदव्यासः भवति वेदान्तदर्शनस्य एव रचनाकारः। तस्य अन्य नाम अपि बादरायणः भवति। परित्यजन्तु एतत् सर्वमेव। प्रश्नः अस्ति, कः निरुक्तकारः, यास्कः भवति निरुक्तकारः। सायणाचार्यद्वारा भवति वेदभाष्यकारः, वेदभाष्यकारः सायणाचार्यः। नाट्यशास्त्रकारः भरतमुनिः। पुनश्च दर्शनशास्त्र न्यायदर्शनस्य प्रवक्ता भवति गौतम ऋषिः अथवा गौतम महर्षि गौतमः। अस्तु, अग्रे पश्यामः। गौतमस्य अन्य एकं नाम अस्ति अक्षपादगौतमः इति। एतत् सर्वं किञ्चित् स्मरणे स्थापयन्तु। अग्रे पश्यामः। परवर्ती प्रश्नः अस्ति, चतुर्थः प्रश्नः, सायण आचार्यः कः। सायणाचार्यः कः भवति। ब्रह्मसूत्रभाष्यकारः, धर्मशास्त्रप्रणेता, गीताटीकाकारः, वेदभाष्यकारः। चत्वारः विकल्पाः सन्ति। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं पश्यामः चेत् अत्र सायणाचार्यः भवति वेदभाष्यकारः इति। पूर्वस्मिन् प्रश्ने एव चर्चां कृतवन्तः। सायणाचार्यः कः भवति, सायणाचार्यः भवति एव वेदभाष्यकारः इति। भवन्तः एतदपि किञ्चित् कमेण्ट् बाक्स् मध्ये वदन्तु, यतोहि साम्प्रतिककाले जनाः अपि हिन्दीभाषया इच्छन्ति, केचन अपि ओडियाभाषया अपि पाठयन्ति एव। अतः भवन्तः कया भाषया पठितुम् इच्छन्ति, एतत् निश्चयेन कमेण्ट् बाक्स् मध्ये वदन्तु। भवन्तः हिन्दीभाषा इच्छन्ति अथवा ओडियाभाषा इच्छन्ति, या भाषया भवन्तः इच्छन्ति अहं तया भाषया एव प्रश्नानाम् अर्थं बोधयामि, विषयाणाम् अपि स्पष्टतां कारयामि। अतः अवश्यं भवन्तः एतत् तत्र कमेण्ट् बाक्स् मध्ये वदन्तु एव कया भाषया भवन्तः इच्छन्ति विषयम्। अस्तु, प्रश्नं प्रति गच्छामः। विषये पुनश्च प्रविशामः। सायणाचार्यः कः भवति, वेदभाष्यकारः सायणाचार्यः भवति। पूर्वस्मिन् प्रश्ने एव चर्चां कृतवन्तः। तथैव ब्रह्मसूत्रभाष्यकारः कः अस्ति। ब्रह्मसूत्र इत्युक्ते वेदान्तदर्शनं भवति। वेदान्तदर्शनस्य भाष्यकारः, वेदान्तदर्शनस्य प्रवक्तः भवति, नाम प्रवर्तकः भवति एव बादरायण। तस्य अन्य नाम अपि वेदव्यासः अस्ति, कृष्णद्वैपायनः अपि भवति। तस्य भाष्यकारः त्रयं वर्तन्ते एव।
पुनश्च अस्ति धर्मशास्त्र पुनश्च गीता टीकाकारः त्यजन्तु एव। अत्र सम्यक् उत्तरं भवति सायणाचार्यकः वेदभाष्यकारः भवति सायणाचार्यः इति। परवर्ती प्रश्नः भवति ज्योतिषाधारेण वेदानां तिथिनिर्धारको विद्वान् एतेषु कः वर्तते। ज्योतिषाधारेण वेदानां तिथिनिर्धारको विद्वान् एतेषु कः वर्तते। चत्वारः प्रश्नाः सन्ति। मैकडोनाल्ड् महोदयः, मैक्समुलर् महोदयः, बालगङ्गाधर तिलकः, विंटर निस्। सम्यक् अस्ति एव। वदन्तु भवन्तः अपि एतेषु वेदानां तिथिनिर्धारको विद्वान् कः भवति। समीचीनम् उत्तरं किं भवति अवश्यं कमेण्ट् बाक्स् मध्ये वदन्तु एव। पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति बालगङ्गाधर तिलकः एव। बालगङ्गाधर तिलक महोदय एव अत्र किं करोति, वेदानां तिथिनिर्धारणं करोति एव। वेदानां तिथिनिर्धारको कः अस्ति, बालगङ्गाधर तिलकः एव। अन्य विकल्पः पश्यन्तु मैक्समुलर् महोदय। अन्येषां तथा वेदक्षेत्रे तथा योगदानं नास्ति यथा मैक्समुलर् महोदयस्य अस्ति। मैक्समुलर् महोदयः वेदानां रचनां करोति, आङ्ग्लभाषायाम् अनुवादं करोति, ऋग्वेदस्य अनुवादं करोति। अतः अत्र सम्यक् उत्तरं भवति एव बालगङ्गाधर तिलकः इति। बालगङ्गाधर तिलक महोदय एव वेदानाम् एव तिथिनिर्धारणं ज्योतिषाधारेण तिथिनिर्धारणं करोति एव। परवर्ती प्रश्नं प्रति गच्छामः। एतेषु कतमः अवार्चिनः ब्राह्मणग्रन्थः। ये खलु चत्वारः विकल्पाः सन्ति, तेषु कः एव अवार्चिनः ब्राह्मणग्रन्थः भवति। गोपथब्राह्मणः, शतपथब्राह्मणः, ऐतरीयब्राह्मणः, ताण्ड्यब्राह्मणः। एवं प्रकारेण चत्वारः विकल्पाः सन्ति किल। एतेषु कतमः अवार्चिनः ब्राह्मणग्रन्थः भवति। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। कः विकल्पः सम्यक् भवति। ततः पूर्वं किञ्चित् ब्राह्मणग्रन्थानां विषये एकवारम् अवलोकनं कुर्वन्तु। वेदाः सन्ति, जानन्ति किल, चत्वारः वेदाः सन्ति। तेषां ब्राह्मणानां विषये अपि सामान्यज्ञानमपि ग्रहणं कुर्वन्तु। ऋग्वेदस्य किं भवति, ब्राह्मणद्वयं भवति। एकमस्ति ऐतरीय, अनन्तरम् अस्ति कौष्टिकीय। तस्य अन्यनामपि साङ्ख्यायनमपि वदन्ति अपि। तथैव यजुर्वेदं पश्यन्ति चेत् यजुर्वेदस्य अपि भागद्वयम् अस्ति। एकमस्ति शुक्लयजुर्वेदः, अन्यमेकमस्ति कृष्णयजुर्वेदः। शुक्लयजुर्वेदस्य ब्राह्मणः भवति शतपथब्राह्मणः, कृष्णयजुर्वेदस्य ब्राह्मणः भवति तैत्तरीयब्राह्मणः इति। तथैव सामवेदस्य यदि पश्यामः चेत् ताण्ड्य 25, पुनश्च 26, सामविधान, औषेय, देवताध्यायः, उपनिषत्, एवं प्रकारेण मन्त्रब्राह्मणाः सन्ति एव। पुनश्च अथर्ववेदस्य गोपथब्राह्मणः भवति। अतः प्रश्नः अस्ति एव, एतद् ज्ञातवन्तः किल, एतदपि स्क्रीन्शाट् नेतुमपि अर्हन्ति। एतद् पश्यन्तु, एतेषु अवार्चिनब्राह्मणग्रन्थः कः, गोपथः, शतपथः, ऐतरीय, ताण्ड्य। समीचीनम् उत्तरं किं भवति भवन्तः अपि वक्तुम् अर्हन्ति। अत्र पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति। एतेषु अवार्चिनब्राह्मणः भवति एव गोपथब्राह्मणः इति। एतेषु कः अवार्चिनब्राह्मणः अस्ति, गोपथब्राह्मणः एव अवार्चिनब्राह्मणः अस्ति अथर्ववेदस्य। परवर्ती प्रश्नं प्रति गच्छामः। सप्तमः प्रश्नः अस्ति, एतेषु कतमो ब्राह्मणग्रन्थः महाब्राह्मणत्वेन प्रथितः। एतेषु कतमो ब्राह्मणग्रन्थः महाब्राह्मणत्वेन प्रथितः। गोपथ, ताण्ड्य, ऐतरीय, शतपथ। एकवारं पुनश्च पश्यन्तु। एतेषु कतमो ब्राह्मणग्रन्थः महाब्राह्मणत्वेन प्रथितः। गोपथः, ताण्ड्य, ऐतरीय, शतपथ। ब्राह्मणग्रन्थानां विषये तु दर्शितवान्, पुनश्च न दर्शयामि। समीचीनम् उत्तरं किं भवति अत्र भवन्तः वक्तुम् अर्हन्ति एव। ब्राह्मणग्रन्थः महाब्राह्मणत्वेन प्रथितः भवति। अत्र महाब्राह्मणत्वेन प्रथितः भवति ताण्ड्य इति। सामवेदस्य ताण्ड्यब्राह्मणः एव किं भवति, 25 ताण्ड्य सामवेदस्य ब्राह्मणः एव महाब्राह्मणत्वेन एव किं भवति, प्रथितः भवति एव। सम्प्रति परवर्ती प्रश्नं प्रति गच्छामः। इदानीं ज्ञातवन्तः वेदानां विषये एव प्रायतः अधिकाधिकचर्चा अभवत्। इदानीं सम्प्रति अन्येषां विषये एकवारं चर्चां कुर्मः एव। परवर्ती प्रश्नः अस्ति, परवर्ती प्रश्नः भवति, क्षणमेकम्। आम्, शाकटायनकृतस्य ऋक्तन्त्रस्य आधारभूतः वेदः कः अस्ति। महर्षि शाकटायन कृतस्य ऋक्तन्त्रस्य आधारभूतः वेदः कः अस्ति। क्षम्यतां, ऋग्वेदे अस्ति, यजुर्वेदे अस्ति, सामवेदे अस्ति, अथर्ववेदे अस्ति। पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति शाकटायनकृतस्य ऋक्तन्त्रस्य आधारभूतः वेदः भवति एव। सम्यक् विकल्पः भवति अत्र तृतीयविकल्पः एव। तृतीयविकल्पः सामवेदः एव भवति। शाकटायनकृतस्य ऋक्तन्त्रस्य आधारभूतः वेदः भवति सामवेदः। सामवेदः भवति शाकटायनकृतस्य ऋक्तन्त्रस्य आधारभूतः वेदः एव।
एतेषां वेदानां विषये अपि सामान्यरूपेण ज्ञातव्यमेव। प्रारम्भिकसमये अपि उक्तवान्, अत्रापि पुनश्च वदामि सामवेदविषये। सामवेद किमस्ति? गानात्मकं भवति एव, गयात्मकं भवति, गानात्मकं वर्तते एव। अस्तु, अग्रे गच्छामः परवर्ती प्रश्नं प्रति। नवम प्रश्न अस्ति, चरणवैद्यशाखासम्बन्धवेदविशेषः कः? चरणवैद्यशाखासम्पर्कया वेदविशेषः कः वर्तते? नवमः प्रश्नः अस्ति एव। ऋग्वेदे, सामवेदे, यजुर्वेदे, अथर्ववेदे। प्रश्नम् एकवारम् अवगच्छन्ति चेत् उत्तरं स्वयमेव भवन्तः दातुम् अर्हन्ति एव। प्रश्नः अस्ति चरणवैद्यशाखा। वैद्य इत्युक्ते किं भवति एव? औषधीयसम्पर्कीय। औषधीयसम्पर्कीयवेदं किं भवति? अथर्ववेदः वर्तते। औषधीयसम्पर्कीयवेदः कः भवति? अथर्ववेदः भवति। अतः पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति एव अथर्ववेदः इति। चरणवैद्यशाखासम्पर्कीयवेदः भवति अथर्ववेदः इति। समीचीनम् उत्तरम् अत्र भवति अथर्ववेदः इति। अथर्ववेद किमस्ति? आयुर्वेदसम्पर्कीय नाम किमत्र भवति? विषयाः सन्ति। स्वास्थ्यस्य रक्षा कथं करणीयं, कथं जीवनं यापनीयम् इत्यादि विषये तत्र अधिकाधिक उल्लेखः अस्ति। चतुर्षु वेदेषु अस्माकम् अन्तिमवेदो भवति एव अथर्ववेदः। वेदत्रयी मध्येपि अथर्ववेदः न आगच्छति। यतो वेदत्रयी किं भवति? ऋग्वेद, सामवेद, यजुर्वेद इति आगच्छति। अथर्ववेद अनन्तरम् आगच्छति। अतः वक्तुं पारयन्ति वैद्यसम्पर्कीय औषधीयसम्पर्कीय वेदः किमस्ति? अथर्ववेदः इति। परवर्ती प्रश्नं प्रति गच्छामः। निरुक्तस्य नामान्तरम् अस्ति किम्? आकरणं, व्युत्पत्ति, निघण्टुः, शिक्षा। निरुक्तस्य अन्यनाम किम् अस्ति इति प्रश्नं करोति एव। निरुक्तस्य नाम अन्तरं किम् अस्ति? नामान्तरम् इत्युक्ते निरुक्त इति शब्दस्य द्वितीयं नाम किम् अस्ति? अन्तरम् इत्युक्ते त्यक्त्वा, निरुक्त इति शब्दं त्यक्त्वा निरुक्तस्य अन्यनाम किम् अस्ति? पर्यायवाचि प्रतिशब्दं किम् अस्ति इति पृच्छति एव। समीचीनम् उत्तरं पश्यामः। चत्वारि विकल्पाः सन्ति एव। एकमस्ति आकरणं, व्युत्पत्ति, निघण्टुः, शिक्षा। समीचीनम् उत्तरं किं भवति? भवन्तः वक्तुम् अर्हन्ति एव। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति एव। निरुक्तस्य अन्तरं, निरुक्तनाम अन्तरं किं भवति? निघण्टुः इति। निरुक्तस्य अन्यनाम किम् अस्ति? निघण्टुः इति। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्न 11 प्रश्न तस्य पश्यामः। वैदिकमन्त्र उच्चारणे स्वरस्य प्रमुखो भेदः कति? यत् खलु वैदिकमन्त्राः सन्ति तेषाम् उच्चारणसमये स्वरस्य उच्चारणभेदः प्रमुखतः कति भवन्ति? वैदिकमन्त्रः अधिकाधिक कुतः उपलभ्यते? वैदिकमन्त्रः यदि भवन्तः पश्यन्ति, वैदिकमन्त्रः भवताम् अधिकाधिक उपलभ्यते एव ऋग्वेदे। ऋग्वेदे एव भवतां वैदिकमन्त्राणाम् अधिकाधिक प्रयोगः दृश्यते। वैदिकमन्त्राणां प्रयोगः, उत्पत्ति सर्वमेव तत्रैव भवति। अतः वदन्ति ऋषयः मन्त्रद्रष्टारः इति। परित्यजन्तु एव सम्प्रति प्रसङ्गं प्रति आगच्छामः। वैदिकमन्त्र उच्चारण स्वरस्य प्रमुखभेदाः कति भवन्ति? अत्र चत्वारि विकल्पाः सन्ति। 3, 6, 4, 2। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। वैदिकमन्त्र उच्चारणसमये स्वरस्य कति भेदाः भवन्ति? पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति एव 3 इति। वैदिकमन्त्र उच्चारणे स्वरस्य 3 भेदाः भवन्ति। एकं भवति, तेषां विषये अपि ज्ञातव्यम्। एकं भवति एव स्वर नाम ह्रस्वस्वर, ह्रस्व, दीर्घ, प्लुत। यथा अस्ति शब्दानाम् उच्चारणं तथैव अत्र न भवति। यथा स्वरवर्णे भवति स्वरः, ह्रस्वस्वर, दीर्घस्वर, प्लुत, अत्र किञ्चित् भिन्नं भवति। उदात, अनुदात, उदात, अनुदात, स्वरित, एवं प्रकारेण भेदत्रयम् अत्र भवति। भवतु एव अत्र कति भेदाः भवन्ति? मुख्यतः प्रमुखतः 3 भेदाः भवन्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। 12 प्रश्नः अस्ति। जगति छन्दसि वर्णसङ्ख्या का? जगति यत् छन्दसि छन्दः भवति, छन्दसन्दर्भात् प्रश्नः आगच्छति। जगति छन्दसि वर्णसङ्ख्या का अस्ति? 42, 44, 48, 40, एवं प्रकारेण 4 विकल्पाः सन्ति एव। जगस्य छन्दसि वर्णसङ्ख्या का अस्ति? 42, 44, 48, 40। 4 विकल्पाः सन्ति। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र पश्यामः चेत् जगस्य छन्दसि वर्णसङ्ख्या भवति 48। जगस्य छन्दसि वर्णसङ्ख्या का अस्ति? 48 एव जगस्य छन्दसि वर्णसङ्ख्या भवति। एतत् किञ्चित् स्मरणे स्थापनीयमेव। परवर्ती प्रश्नं प्रति गच्छामः। 13 प्रश्नः। शिक्षाग्रन्थाः वेदानां केषां विधीनां निरूपकाः वर्तन्ते? यत् शिक्षाग्रन्थाः सन्ति ते खलु वेदानां केषां विधीनां निरूपकाः वर्तन्ते? कालनिर्धारणविधीनां,
व्याकरणविधीनां निर्वचनविधीनाम् उच्चारणविधीनां। समीचीनम् उत्तरं किमस्ति भवन्तः वक्तुम् अर्हन्ति एव। शिक्षाग्रन्थाः सन्ति किल, वेदानां शिक्षाग्रन्थाः सन्ति, तत्र ये शिक्षाग्रन्थाः किमर्थं सन्ति इति सामान्यरूपेण प्रश्नम् आगच्छति एव। पश्यन्तु, शिक्षाग्रन्थानां विषये, शिक्षाग्रन्थानां भिन्न भिन्न नाम, वेदानां भिन्न भिन्न शिक्षाग्रन्थाः सन्ति, यथा पाणिनीयशिक्षा भवति, उच्चारणशिक्षा भवति, एवं भिन्न भिन्न शिक्षाग्रन्थाः सन्ति। तेषां मुख्यलक्ष्यं किं भवति एव, वेदमध्ये शिक्षाग्रन्थानां मुख्यलक्ष्यं किम् अस्ति, सामान्यम् अर्थं भवति। पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति उच्चारणशिक्षा इति। शिक्षाग्रन्थः वेदानां केषां विधीनां निरूपकः वर्तन्ते, तत् उत्तरं भवति उच्चारणविधीनाम् एव निरूपकः वर्तन्ते एव। परवर्ती प्रश्नं प्रति गच्छामः। अशतो मा सद्गमय उक्ति इयं कस्य उपनिषदात् वर्तते? अशतो मा सद्गमय इति उक्ति कस्यम् उपनिषदात् वर्तते? केन उपनिषदात्? कठोपनिषदात्, ईशोपनिषदात्, बृहदारण्यकोपनिषदात्। समीचीनम् उत्तरं किं भवति, भवन्तः वक्तुम् अर्हन्ति एव। अष्टो मा सद्गमयो इति उक्ति कस्याम् उपनिषदयं वर्तते? पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति बृहदारण्यक उपनिषदात् एव भवति। एतदुक्ति कुतः गृह्यते एव? बृहदारण्यक उपनिषदात् एव गृहीतं भवति। तथैव यदि पश्यामः, अन्य उपनिषदानां विषये अपि ज्ञातव्यं। कठोपनिषदात् अपि प्रश्नः आगच्छति, ऐतरेय उपनिषदात् अपि प्रश्नः आगच्छति, माण्डुक्य उपनिषदात् अपि प्रश्नः आगच्छति, यथा मण्डूक उपनिषदात्, क्षम्यतां, सत्यमेव जयते इयम् उक्ति कुतः आगच्छति इत्युक्ते मण्डूक उपनिषदात् वा माण्डुक्य उपनिषदात् एव आगच्छति। तथा परवर्ती प्रश्नः आगन्तुमपि अर्हति एव। ऐतरेय उपनिषदात् उत्तिष्ठ जाग्रत प्राप्तवरान् निबोधयत्, एतत् कुतः आगच्छति? एतद् आगच्छति तैत्तिरीय उपनिषदात् एव भवतः आगच्छति। तथैव मातृवत्, क्षम्यताम्, उत्तिष्ठत जाग्रत प्राप्तवरान् निबोधयत्, एतद् वाक्यं कुतः आगच्छति इत्युक्ते कठोपनिषदात् भवति एव। तथैव सहना भवतु सहना भुनस्तु सह वीर्यं करवावहै, एतद् वाक्यं कुतः गृहीतः भवति? कठोपनिषदात् एव आगच्छति। तथैव सत्यं वद धर्मं चर स्वाध्यायम् आत्मप्रमदः, एतद् वाक्यं कुतः आगच्छति? तैत्तिरीय उपनिषदात् आगच्छति एव। अतः एतत् सर्वं सामान्यरूपेण उपनिषदानां वाक्यान्यपि किञ्चित् स्मरणे स्थापनीयम् एव। अशतो मा सद्गमय कुतः आगच्छति? बृहदारण्यक उपनिषदात् एव आगच्छति एव। तत्त्वमसि एतत् कुतः आगच्छति? छान्दोग्योपनिषदात् आगच्छति। एतत् सर्वं किञ्चित् स्मरणे स्थापनीयम् एव। सम्प्रति अग्रे गच्छामः परवर्ती प्रश्नं प्रति। 15 प्रश्नः अस्ति। वेदत्रयी इति के गण्यन्ते? वेदत्रयी नाम्ना के च वेदाः गण्यन्ते भवति एव। ऋग् यजुर् अथर्ववेदाः, श्याम यजुर् अथर्ववेदाः, ऋग् यजुर् सामवेदाः, पुनश्च ऋग् साम अथर्ववेदाः। किञ्चित् एतदपि अवगच्छन्तु, वेदः इत्युक्ते चत्वारः सन्ति एव, अत्र संशयः नास्ति, अस्माकं मनसि अपि कदाचित् न आगच्छति। किन्तु वेदत्रयी इत्युक्ते अत्र कदाचित् मनसि संशयः आगच्छति। त्रयवेदाः के? प्रमुखवेदाः भवन्ति वेदत्रयी इति। तत्र त्रयवेदाः के भवन्ति? तत्र ज्ञातव्यं भवति ऋग्वेदः, सर्वपुरातनवेदः भवति ऋग्वेदः, तदनु अस्ति यजुर्वेदः, गद्यात्मकवेदः भवति यजुर्वेदः, पुनश्च अस्ति सामवेदः। एते त्रयः सी विकल्पः एव सम्यक् अत्र भवति एव। ऋग् यजुर् साम एते त्रयवेदाः एव भवन्ति। वेद त्रिषु वेदेषु अथर्ववेदस्य आगमनं न भवति, अतः सम्यक् विकल्पः अत्र भवति तृतीय विकल्पः ऋग् यजु साम वेदः एव सम्यक् विकल्पः भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। कस्मिन् वेदे यम संवाद सूक्तं विद्यते? कस्मिन् वेदे यम संवाद सूक्त विद्यते? ऋग्वेदे, यजुर्वेदे, अथर्ववेदे, सामवेदे। प्रकार इदं प्रकारम् अत्र चत्वारः विकल्पाः सन्ति। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। कस्मिन् वेदे यमयमि संवादः वर्तते? पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति एव। ऋग्वेदे एव एतस्मिन् विषये यमयमि संवादविषये एव उल्लिखितः भवति एव। परवर्ती प्रश्नः अस्ति। कः उपनिषद् यमनचिकेता संवादं प्रस्तौति? वयं जानीमः एव उपनिषदः सन्ति एव। उपनिषदेषु का उपनिषद् यमनचिकेता विषय संवादं प्रस्तौति? कठोपनिषद्, केनोपनिषद्, बृहदारण्यकोपनिषद्, पुनश्च श्वेताश्वेत उपनिषद् इति। वदामि चेत् अहं सर्वां प्रत्येकम् उपनिषद् न पठितवान्, सर्वान् उपनिषदान् अपि न अधीतवान्। यदि अधीतवान् चेत् एकमेव उपनिषदम् अधीतवान्, तद् भवति एव कठोपनिषदम्।
अतः सम्यक् रूपेण भवन्तः वक्तुम् अर्हन्ति उपनिषदानामपि पठनीयमेव। उपनिषदान् यदि न पठामः चेत् तथा ज्ञानप्राप्तिः न भवति। उपनिषदे बहु ज्ञानं वर्तते एव। प्रश्नः अस्ति का उपनिषद् यमनचिकेता संवादं प्रस्तौति। पश्यामः चेत् तत्र समीचीनं विकल्पं भवति एव कठोपनिषदेव। कठोपनिषदे एव किं भवति, जम पुनश्च नचिकेता एतयोः संवादः भवति। सम्पूर्णं वृत्तान्तं न वदामि। नचिकेता इति लघुबालः अस्ति, तस्य पिता भवति, यज्ञं करोति, अनन्तरं सर्वं वृत्तान्तम् अस्ति एव। भवन्तः अपि कठोपनिषदं नाम संगृह्य पठितुम् अर्हन्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। 18 प्रश्नः, इदं वेदाङ्गपुरुषस्य मुखं भवति। पुनश्च वेदसन्दर्भात् एव प्रश्नः अस्ति। एतेषु कः वेदाङ्गपुरुषस्य अथवा वेदपुरुषस्य मुखं भवति? निरुक्तं, व्याकरणं, शिक्षा, छन्दस्। समीचीनम् उत्तरं किम् अस्ति भवन्तः ज्ञातुं पारयन्ति, वक्तुम् अर्हन्ति एव। वेदाङ्गपुरुषस्य मुखं किम् अस्ति? पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति। वाक्यमपि नाम उल्लिखितं भवति बहु नैकेषु स्थानेषु, मुखं व्याकरणं स्मृतम् इति। समीचीनं विकल्पः अत्र किं भवितुम् अर्हति? मुखं व्याकरणं स्मृतम् इत्युक्ते वेदाङ्गपुरुषस्य मुखं भवति व्याकरणम्। एकवारं पुनश्च पश्यन्तु। वेदाङ्गपुरुषस्य नेत्रं भवति एव ज्योतिषम् इत्युक्ते चक्षुः भवति ज्योतिषं, कर्णो भवति एव निरुक्तः, नासिका भवति शिक्षा, मुखं भवति व्याकरणम्। एतावदेव मुखमध्ये एव चतुर्णामेव समाप्तिः भवति। कर्णं प्रति आगच्छति निरुक्तः, नासिका प्रति आगच्छति शिक्षा, ज्योतिषं भवति नेत्रे, मुखे भवति व्याकरणम्। अनन्तरमेव हस्ते अस्ति कल्पः, नाम पादौ अस्ति एव छन्दः। अस्तु, अग्रे पश्यन्तु। परवर्ती प्रश्नं प्रति गच्छामः। अत्र तु सम्यक् उत्तरं किम् अभवत्? व्याकरणम् इति अभवत्। परवर्ती प्रश्नं प्रति गच्छन्तु। परवर्ती प्रश्नः अस्ति, गायत्रीमन्त्रस्य उपास्यः देवतः कः? गायत्रीमन्त्रस्य उपस्य देवता का अस्ति? 4 विकल्पाः सन्ति। अग्नि, विष्णु, सविता, रुद्र। अत्र पश्यामः चेत् समीचीनम् उत्तरं भवति गायत्रीमन्त्रस्य उपस्था देवता सविता इति। अत्र सम्यक् विकल्पः भवति एव सविता इति। परवर्ती प्रश्नं प्रति गच्छामः। पुरोहित इति उपाधिना सम्बन्धो देवः कः वर्तते? पुरोहितो इति उपाधिना सम्बन्धो देवः कः वर्तते? सम्यक् उत्तरं पश्यामः चेत् अग्निः एव अत्र सम्यक् उत्तरं भवति। अग्निः एव पुरोहितो इति उपाधिना सम्बन्धो देवः एव भवति एव। अत्र देवतां पश्यन्तु। ऋग्वेदस्य देवता भवति अग्नि, यजुर्वेदस्य वायु, सामवेदस्य सूर्यः, अथर्ववेदस्य सोमः भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। उरुक्रम इति कस्य नामान्तरम्? उरुक्रम इति कस्य नामान्तरं भवति? शिवस्य, विष्णोः, रुद्रस्य, अग्नेः। एवं प्रकारेण 4 विकल्पाः सन्ति एव। समीचीनम् उत्तरं किं भवति वक्तुम् अर्हन्ति? उरुक्रमः इति अत्र समीचीनं विकल्पः भवति। विष्णुः एव अपरनाम भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। अनुष्टुप् बाणिः कति? अनुष्टुप् कति बाणिः सन्ति? पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति 32 बाणिः भवति एव। परवर्ती प्रश्नः अस्ति, एतेषु मात्रावृत्तं किम्? मात्रावृत्तं किम् अस्ति? शिखरिणी, उपजातिः, स्नग्धरा, आर्यवृत्तं। पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति एव आर्यवृत्तमेव मात्रावृत्तं भवति एव। परवर्ती प्रश्नः अस्ति 24 प्रश्नः। छन्दशास्त्रे गणानां संख्या का अस्ति? छन्दशास्त्रे गणानां संख्या का अस्ति? सम्यक् विकल्पः पश्यामः चेत् तत्र समीचीनं विकल्पः भवति 8 छन्दशास्त्रे गणानां संख्या भवति 8 एव। परवर्ती प्रश्नं प्रति गच्छामः। एतेषु वृत्तेषु कतमं दीर्घतमं? मालिनी, सार्धलक्रीडितम्, अनुष्टुप्, स्नग्धरा। पश्यामः चेत् तत्र समीचीनं विकल्पः भवति एव स्नग्धरा एव बृहत्तमं दीर्घतमम् एव वृत्तं भवति एव। समीचीनं भवति स्नग्धरा एव बृहत्तरम् अथवा दीर्घतरं भवति। अनुष्टुप् वृत्तस्य प्रतिपादितं पञ्चमो वर्णो भवति। अनुष्टुप् छन्दे यद् वृत्तं भवति तत्र पञ्चमो वर्णः किं भवति? सम्यक् विकल्पः पश्यामः चेत् पञ्चमवृत्तं भवति वा पञ्चमवर्णो भवति लघु। मूलतः क्रमेण षड्वर्णाः लघवो भवन्ति। मूलतः क्रमेण षष्ठवर्णः किं भवति? लघवो भवन्ति। कस्मिन् छन्दसि? अत्र पश्यामः चेत् समीचीनम् अत्र उत्तरं भवति एव मालिनी छन्दसि। समीचीनम् उत्तरं भवति मालिनी छन्दसि किं भवति? षष्ठवर्णः लघु भवति। परवर्ती अस्ति वैदेही पश्यां लयद्विभक्तं मस्सेतुना फेनिलम् अम्बुरासिं छायापथेनैव शरत् प्रसन्नं
आकाशम् आविष्कृतचारुतारम् इति पद्ये किं वृतम्? एतस्मिन् श्लोके किं वृतम् अस्ति इति प्रश्नं करोति एव। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति इन्द्रवृज्जा छन्दमेव अत्र भवति। अन्तिमं प्रश्न नवविंशति प्रश्नः अस्ति आर्यवृत्ते प्रथमवादे वर्णसङ्ख्या भवति। आर्यवृत्तम् अस्ति खलु तत्र प्रथमवादे नास्ति प्रथमपादे कति वर्णाः सन्ति इति प्रश्नं करोति। अत्र समीचीनम् उत्तरं भवति 12 वर्णाः संख्या वर्णानां संख्या भवति 12। न गणस्य सङ्केतः अस्ति। यदि न गणः अस्ति तस्य सङ्केतः किम् अस्ति? ISI, III, SIS अथवा SSS। पश्यामः चेत् तत्र समीचीनम् उत्तरं किं भवति एकवारं भवन्तमपि कामेण्ट् बाक्स् मध्ये वदन्तु। न गणस्य सङ्केतः भवति III इति। मित्राणि एतदेव आसीत् यत्र वयम् अधिकाधिकः वेदानां पुनश्च छन्दानां विषये चर्चां कृतवन्तः। पुनश्च अग्रे मिलामः संस्कृतसाहित्यसम्पर्के इतोपि चर्चयामः। विरमामि मित्राणि। नमस्तु मे। धन्यवाद। जयतु भारतं वदतु संस्कृतं। वन्दे मातरं। धन्यवाद मित्राणि।